ॐ श्री गंगादेव्यै नमः। समृद्धं सौभाग्यं सकलवसुधाया किमपि तन् महेश्वर्यं लीलाजनितजगतः खण्डपरशोः। श्रुतीनां सर्वस्वं सुकृतमथ मूर्तं सुमनसाम् सुधा सौन्दर्यं दैशलिलमशिवं नः शमयतु। दरिद्राणां दैन्यं दुरितमथ दुर्वासनहृदां द्रुतं दूरीकुर्वन् सकृदपि गतो दृष्टिसरणिम्। अपिद्रागा विद्या द्रुमदलन दीक्षा गुरुरिह प्रवाहस्ते वारां श्रियमयमपारां दिशतु नः। उदञ्चन्मार्दण्डस्फुटकपटहेरम्बजननी कटाक्षव्याक्षेप क्षणजनितसंक्षोभनिवहा। भवन्तु त्वङ्गन्तो हरशिरसि गङ्गातनुभुवः स्तरङ्गाः प्रोत्तुङ्गा दुरितभयभङ्गाय भवताम्। तवालम्बादम्बस्फुरदलघुगर्वेण सहसा मया सर्वे वज्ञां सरणिमथ नीताः सुरगणाः। इदानीमौदास्यं भजसि यदि भागीरथि तदा निराधारो हारोदिमि कथय केशामिह पुरा। स्मृतिं याता पुंसामकृतसुकृतानामपि च या हरन्त्यंस्तस्तन्द्रान् तिमिरमिव चन्द्रांशुशरणिः। इयं सा ते मूर्ति सकलसुरसंसेव्यसलिला ममान्तः सन्तापं त्रिविधमपि पापं च हरताम्। अपि प्राज्यं राज्यं तृणमिव परित्यज्य सहसा विलोलद्वानीरं तव जननि तीरं श्रितवताम्। सुधातः स्वादीयः सलिलभरमातृप्तिपिबतां जनानामानन्दः परिहसति निर्वाणपदवीम्। प्रभाते स्नादीनां नृपतिरमणीनां कुचतटी गतो यावन्मादर्मिलति तव तोयैर्मृगमदः। मृगास्तावद्वैमानिकशतसहस्रैः परिवृता विशन्ति स्वच्छन्दं विमलवपुषो नन्दनवनम्। स्मृतं सद्यः स्वान्तं विरचयति शान्तं सकृदपि प्रगीतं यत्पापं झटिति भवतापं च हरति। इदं तद्गङ्गेति श्रवणरमणीयं खलु पदं मम प्राणप्रान्ते वदनकमलान्तर्विलसतु। यदन्तः खेलन्तो बहुलतरसन्तोषभरिता नकाकानाकाधीश्वर नगरसाकाङ्क्षमनसः। निवासाल्लोकानाञ्जनिमरणशोकापहरणं त्वदेतत्तेति
धीरं श्रमसमनधीरं भवतु नः न यत्साक्षाद् वेदैरपि गलितभेदैरवसितं न यस्मिन् जीवानां प्रसरति मनोवागवसरः निराकारं नित्यं निजमहिमनिर्वासिततमो विशुद्धं यत्तत्त्वं सुरतटिनितत्त्वं न विषयः महादानैर्ध्यानैर्बहुविधवितानैरपि जयन् न लभ्यं घोराभिः सुविमलतपोराशिभिरपि अचिन्त्यन्तद्विष्णोः पदमखिलसाधारणतया ददानाकेनासीत् त्वमिह तुलनीया कथय नः नृणामीक्षामात्रादपि परिहरन्त्या भवभयं शिवायास्ते मूर्धेः क इह महिमानं निगदतु अमर्षं म्लानायाः परममनुरोधं गिरिभुवो विहाय श्रीकण्ठः शिरसि नियतं धारयति याम् विनिन्द्यान्युन्मत्तैरपि च परिहार्याणि पतितैरवाच्यानि भ्रात्यैः सपुलकमपास्यानि पिशुनैः हरन्ति लोकानामनवरतमेनांसि कियतां कदाप्यश्रान्ता त्वं जगति पुनरेका विजयसे स्खलन्ति स्वर्लोकादवनितलशोकापहृदये जटाजूटग्रन्थौ यदसि विनिबद्धा पुरभिदा अये निर्लोभानामपि मनसि लोभं जनयतां गुणानामेवायं तव जननि दोषः परिणतः जडानन्दान् पङ्गून् प्रकृतिवधिरानुक्तिविकलान् गृहग्रस्तानस्तानखिलदुरित जडानन्दान् पङ्गून् प्रकृतिवधिरानुक्तिविकलान् ग्रहग्रस्तानस्ताखिलदुरितनिस्तारसरणीन् निलिम्बैर्निर्मुक्तानपि च निरयान्तर्निपततो नरानं वत्रातुं त्वमिह परमं भेषजमसि स्वभावस्वच्छानां सहजशिशिराणामयमपारस्ते मादर्जयति महिमा कोऽपि जगति मुदायं गायन्ति द्युतलमनवद्यद्युतिभृतः समासाद्याद्याभिः स्फुटपुलकसान्द्रासगरजाः कृतक्षुद्रैनस्कानथ झटिति सन्तप्तमनसः समुद्धर्तुं सन्ति त्रिभुवनतले तीर्थनिवाः अभिप्रायश्चित्तप्रसरणपथातीतचरितान्नरानूरीकर्तुं त्वमिव जननि त्वं विजयसे निधानं धर्माणां किमपि च विधानं नवमुदां प्रधानं तीर्थानाममलपरिधानं त्रिजगतः
समाधानं बुद्धेः अथ खलु तिरोधानमधियां श्रियामाधानं नः परिहरतु तापं तव वपुः पुरोधावं धावं द्रविणमदिराघूर्णितदृशां महीपानां नानातरुणतरखेदस्य नियतम् ममैवायं मन्तुः स्वहितशतहं दुर्जडधियो वियोगस्ते मातर्यदिह करुणातः क्षणमपि मरुल्लीलालोलल्लहरिलुलितां भोजपटलस्खलत्पांशुभ्रात चूरणविसरत् कौङ्कुमरुचि सुरस्त्रीवक्षोजक्षरदगरुजं वालजटिलं जलं तेजं बालं मम जननजालं जरयतु समुत्पत्तिः पद्मा रमणपदपद्मामलनघा निवासः कन्दर्पः प्रतिभटजटाजूटभवने अथायं व्यासङ्गो हतपतितनिस्तारणविधौ न कस्मादुत्कर्षः स्तव जननि जागर्त जगति नगेभ्यो यान्दीनां कथय तटिनीनां कथमया पुराणां संहर्तुः सुरधुनिकपर्दोधिरुहे नगेभ्यो यान्दीनां कथय तटिनीनां कथमया पुराणां संहर्तुः सुरधुनिकपर्दोधिरुहे कया वा श्रीभर्तुः पदकमलमक्षालिसलिलैस्तुलालेशो यस्यां तव जननि दीयेत कविभिः विधत्तां निःशङ्गं निरवधि समाधिं विधिरहो सुखं शेषेशेतां हरिरविरतं नृत्यतु हरः कृतं प्रायश्चित्तैरलमथ तपोदानयजनैः सवित्रीकामानां यदि जगति जागर्ति भवति अनाथः स्नेहार्द्रां विगलितगतिः पुण्यगतिदां पतन् विश्वोद्धर्त्रीं गदविगलितः सिद्धभिषजम् सुधासिन्धुं तृष्णाकुलितहृदयो मातर्मयं शिशुः सम्प्राप्तस्त्वा महमिह विदध्यासमुचितम् विलीनो वै वैवस्वतनगरकोलाहलभरो गतादूतादूरं क्वचिदपि परेतान् मृगयितुम् विमानानां व्रातो विदलयति वीधिर्दिविशदां कथा ते कल्याणी यदवधि महीमण्डलमगाद् स्फुरत्कामक्रोधप्रबलतरसञ्जातजटिलः ज्वरज्वालाजालज्वलितवपुषां नः प्रतिदिनम् हरन्तां सन्तापं कमपि मरुदुल्लासलहरी छटा चञ्चत्पाथः कणशरणयोः दिव्यसरितः इदं हि ब्रह्माण्डं सकलभुवनाभोगभवनं
तरङ्गैर्यस्यान्तर्लुठति परितस्तिन्दुकमिव स एष श्रीकण्ठप्रविततजटाजूटजटिलो जलानां सङ्घातः स्तव जननि तापं हरतु नः त्रपन्ते तीर्थानि त्वरितमिह यस्योद्धृतिविधौ करं कर्णे कुर्वन्त्यपि किल कपालिप्रभृतयः इमं त्वं मामम्ब त्वमियमनुकम्पार्द्रहृदये पुनाना सर्वेषा मघमथनदर्पं दलयसि श्वपाकानां व्रातैरमितविचिकित्सा विचलितैर्विमुक्तानामेकं किल सदनमेनः परिषदाम् अहो मामुद्धर्तुं जननि घटयन्त्याः परिकरं तव श्लाघां कर्तुं कथमिव समर्थो नरपशुः न कोऽप्येतावन्तं खलु समयमारभ्य मिलितो यदुद्धारादाराद्भवति जगतो विस्मयभरः इतीमामीहान्ते मनसि चिरकालं स्थितवती मयं सम्प्राप्तोऽहं सफलयितुमम्बः प्रणयनः स्ववृत्तिभ्यासङ्गो नियतमथमित्या प्रलपनं कुतर्केष्वभ्यासः सततपरपैशून्यमननम् अपि श्रावं मम तु पुनरेवं गुणगणा नृते त्वत्को नाम क्षणमपि निरीक्षेत वदनम् विशालाभ्यामाभ्यां किमिह नयनाभ्यां खलु फलं नयाव्यामालीढा परमरमणीया तव तनुः अयं हि न्यक्वारो जननि मनुजस्य श्रवणयोर्ययोर्नान्तर्यातः स्तव लहरिलीला कलकलः विमानैः स्वच्छन्दं सुरपुरमयन्ते सुकृतिनः पतन्ति द्राक्पापा जननि नरकान्तः परवशाः विभागोऽयं तस्मिन्न शुभमयमूर्तौ जनपदे न यत्र त्वं लीलादलितमनुजाशेषकलुषा अभिघ्नन्तो विप्रानविरतमुषन्तो गुरुसतीः पिबन्तो मैरेयं पुनरपि हरन्तश्च कनकम् विहाय त्वय्यन्ते तनुमतनुदानाध्वरजुषा मुपर्यम्ब क्रीडन्त्यखिलसुरसम्भावितपदाः अलभ्यं सौरभ्यं हरति सततं यः सुमनसां क्षणादेव प्राणानपि विरहशस्त्रक्षतहृदाम् त्वदीयानां लीलाचलितलहरीणां व्यतिकरात् पुनीते सोऽभिद्रागः पवमानस्त्रिभुवनम् कियन्तः सन्त्येके नियतमिह लोकार्थघटकाः परे पूतात्मानः कति च परलोकप्रणयिनः सुखं शेते मादस्तव खलु कृपातः पुनरयं जगन्नाथ शश्वत्वयि निहितलोकद्वयभरः
भवत्या हि भ्रात्याधमपतितपाखण्डपरिषत् परित्राणस्नेह श्लथयितुमशक्यः खलु यथा ममाप्येवं प्रेमादुरितनिवहेष्वम्ब जगदि स्वभावोऽयं सर्वैरपि खलु यतो दुष्परिहरः प्रदोषान्तर्नृत्यत्पुरमथनलीलोद्धृतजटा तटाभोगप्रेङ्खल्लहरि भुजसन्तानविधुतिः विलक्रोडक्रीडज्वलडमरुडङ्कार स्थिरोधत्तान्तापं त्रिदशतटिनी ताण्डवविधिः प्रदोषान्तर्नृत्यत्पुरमथनलीलोद्धृतजटा तटाभोगप्रेङ्खल्लहरिभुजसन्तानविधुतिः विलक्रोडक्रीडज्वलडमरुटङ्कार स्थिरोधत्तान्तापं त्रिदशतटिनी ताण्डवविधिः सदैव त्वय्येवार्पितकुशलचिन्ताभरमिमं यदि त्वं मामम्ब त्यजसि समयेऽस्मिन् सुविषमे तदा विश्वासोऽयं त्रिभुवनतलादस्तमयते निराधारा चेयं भवति खलु निर्व्याजकरुणा कपर्दादुल्लस्य प्रणयमिलदर्धाङ्गयुवतेः पुरारेः प्रेङ्खन्द्यो मृदुलतरसीमन्तशरणौ भवान्यासापत्न्यः स्फुरितनयनं कोमलरुचा करेणाक्षिप्तास्ते जननि विजयन्तां लहरयः प्रपद्यन्ते लोका कति न भवति मत्र भवति मुपाधिस्तत्रायं स्फुरति यदभीष्टं वितरसि शपेतुभ्यं मातर्मम तु पुनरात्मा सुरधुनि स्वभावादेव त्वय्यमितमनुरागं विधृतवान् ललाटेयालोकैरिह खलु सलीलन्ति लकिता तमोहन्तुं धत्ते तरुणतरमार्तण्डतुलनाम् विलुम्बन्ति सद्यो विधिलिखितदुर्वर्णसरणिं त्वदीया सा मृत्स्ना मम हरतु कृत्स्नामपि शुचम् नरान्मूढांस्तत्तज्जनपदसमासक्तमनसो हसन्तः सोल्लासं विकचकुसुमभ्रातमिषतः पुनानाः सौरभ्यैः सततमलिनो नित्यमलिनान् सखायो नः सन्तु त्रिदशतटिनी तीरतरवः यजन्त्येके देवान् कठिनतरसेवांस्तदपरे वितानव्यासक्ता यमनियमरक्ता कतिपये अहं तु त्वन्नामस्मरणकृतकामस्त्रिपथगे जगज्जालं जाने जननि तृणजालेन सदृशम् अविश्रान्तं जन्मावधि सुकृतजन्मार्जनकृतां सतां श्रेयः कर्तुं कति न कृतिनः सन्ति विबुधाः निरस्तालम्बानामकृतसुकृतानां तु भवतीं विना मुष्मिन् लोके न परमवलोके हितकरम्
पयः पीत्वा मादस्तव सपदीयादः सहचरैर्विमूढैः संरन् पयः पीत्वा मादस्तव सपदीयादः सहचरैर्विमूढैः संरन्तुं क्वचिदपि न विश्रान्तिमगमम् इदानीमुत्सङ्गे मृदुपवनसञ्चारशिशिरे चिरादुन्निद्रं मां सदय हृदये शायय चिरम् वदानद्रागेव दृढमरमणीयं वरिकरं किरीटे बालेन्दुं नियमय पुनः पन्नगगणैः न कुर्यास्त्वं हेलामितरजनसाधारणतया जगन्नाथस्यायं सुरधुनिसमुद्धारसमयः शरच्चन्द्रश्वेतां शशिशकलशोभालमुकुटां करैः कुम्भाम्भोजे बरभयनिरासौ च दधति सुधाधाराकाराभरणवसनां शुभ्रमकर स्थितां त्वां ये ध्यायन् उदयति न तेषां परिभवः दरस्मिदसमुल्लसद्वदनकान्तिपूरां हृदैर्भवर्ज्वलनभर्जिताननिशमूर्जयन्ती नरान् चिदेकमयचन्द्रिका चयचमत्कृतिं तन्वतीं तनोतु मम शन्तनोः सपदि शन्तनो रङ्गना मन्त्रैर्मीलितमौषधैर्मुकुलितं त्रस्तं सुराणाङ्गणैः स्रस्तं सान्द्रसुधारसैर्विदलितं गारुत्मतैर्ग्रावभिः विचिक्षालितकालियाहितपदे स्वर्लोककल्लोलिनी त्वं तापं तिरयाधुना मम भव ज्वालाबलीढात्मनः द्यूते नागेन्द्रकृत्तिप्रमथगणफणिश्रेणिनन्दीन्दुमुख्यम् द्यूते नागेन्द्रकृत्तिम् प्रमथगणमणिश्रेणिनन्दीन्दुमुख्यम् सर्वस्वं हारयित्वा स्वमथपुरभिदद्राक्पणीकर्तुकामे साकूतं हेमवत्या मृदुलहसितया वीक्षितायास्तवाम्ब व्यालोलोल्लासिवल्गल्लहरिनटघटी ताण्डवं नः पुनातु विभूषितानङ्गरिपोत्तमाङ्गा सद्यः कृतानेकजनार्तिभङ्गा मनोहरोत्तुङ्गजनः तरङ्गा गङ्गामवाङ्गान्यमलीकरोतु इमां पीयूषलहरीं जगन्नाथेन निर्मिताम् यः पठेत् तस्य सर्वत्र जायन्ते सुखसम्पदः। इति श्री गंगादेव्यै नमः।